वाल्मीकि रामायण सुंदर कांडम आपके सामने आज प्रस्तुत है। सप्तम सर्ग, सातवां सर्ग। हमारे इस वीडियो के स्पॉन्सर हैं आदरणीय श्री हिमांशु कच्छावा जी। आइए प्रारंभ करते हैं वाल्मीकि रामायण सुंदर कांड का सप्तम सर्ग। सवेश्मजालं बलवान् ददर्श व्यासक्तवैदूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं निवेशनानां विविधाश्च शालाः प्रधानशङ्खा युधचापशालाः मनोहरश्चापि पुनर्विशाला ददर्श वेश्मा दृशु चन्द्रशालाः गृहाणि नाना वसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिवनिर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोच्छ्रितमेघरूपम् मनोहरं काञ्चनचारुरूपं रक्षोऽधिपस्यात्मबलानुरूपं गृहोत्तमं यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रिया ज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं तडिद्भिरम्भो धर्मर्च्यमानं हंसप्रवेकैरिव वाह्यमानं श्रियायुतं खे सुकृतं विमानं यथा नगाग्रं बहुधातु चित्रं यथा नभश्च ग्रहचन्द्रचित्रं ददर्शयुक्तीकृतचारुमेघ चित्रं विमानं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाकृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णा पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि वनानि चित्राणि सरोवराणि
पुष्पावयं नाम विराजमानं रत्नप्रभाभिश्च विघूर्णमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानम् कृताश्च वैदूर्य मया विहंगा रूप्यप्रवालैश्च तथा विहंगाः चित्राश्च नाना वसुभिर्भुजंगा जात्यानुरूपास्तुरगाः शुभांगाः प्रवालजाम्बू नदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षा दिवभान्तिपक्षाः कृता विहंगाः सुमुखाः सुपक्षाः नियोज्यमानश्च गजासुहस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी चकृता सुहस्ता लक्ष्मीस्तथा पद्मिनीपद्महस्ता इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नागमिव चारुकन्दरं पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्ययेनगमिव चारुकन्दरं ततः स तां कपिरभिपत्यपूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितां पतिगुणवेगनिर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदतिदुःखितं मनः सचक्षुषः प्रविचरतो महात्मनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः।